अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। सर्वादौ प्रमुखाः वार्ताः। हरियाणा राज्ये सर्वेषु विधानसभासनेषु मतदानमद्य। नायब सिंह सैनीः, भूपेंद्र सिंह हुड्डाः, विनेश फोगाटः, दुष्यंत चौटालाः इत्येतान् समेत्य 31,000 प्रत्याशिनः निर्वाचनरणे स्पर्धन्ते। प्रधानमंत्री नरेंद्र मोदी अद्य महाराष्ट्राय प्रदद्यात् प्रायः 56,000 कोटि रूप्यकाणां विकासपरियोजनानाम् उपायनं। मेट्रो रेल यानाय प्रदर्शयेत् हरितपताकां। प्रधानमंत्री कृषक सम्मान निधेः राशिमपि प्रत्यावर्तयेत्। छत्तीसगढ़स्य बस्तर संभागे मृताः 30 नक्सलवादिनः। बृहन्मात्रायां शस्त्राणि अधिगतानि। गृहमन्त्री अमित शाह उक्तवान् यत् 26,200 यावत् नक्सलवादेन मुक्तः भविष्यति देशः। भारतयात्रायामस्ति अर्जेंटीना देशस्य विदेशमन्त्रीपदासीना डायना मोंटिनो इत्येषा। विदेशमन्त्री डॉक्टर जयशंकरेण सह संयुक्तयोगस्य उपवेशनस्य कुर्यात् सह अध्यक्षताम्। हमास समूहेन इस्राएल देशीय आक्रमणे कमांडर जाही यासर औफी इत्यस्य मृत्योः कृता पुष्टि। बेरूत इत्यत्र इस्राएल देशस्य सेनया सततम् आक्रमणं क्रियमाणम्। अथ वार्ताः विस्तृतीकृताः। हरियाणा राज्ये विधानसभा निर्वाचनाय मतदानम् अद्य अर्थात् अक्टोबर मासस्य 5मे दिनाङ्के प्रातः 7:00 सायं 6:00 भवेत्। मतगणना च अक्टोबर मासस्य 8मे दिनाङ्के भविष्यति। हरियाणा प्रदेशे 2,00,00,000 मतदातारः राज्यस्य 32,620,000 मतदानकेन्द्रेषु मतदानं कुर्युः। मतदानप्रक्रियायाः सुचारुरूपेण सञ्चालनं सुनिश्चेतुं निर्वाचनायोगेन कठोरसुरक्षाव्यवस्थाः कल्पिताः सन्ति। केन्द्रीयार्धसैनिकबलैः सह हरियाणारक्षिदलस्य कर्मचारिणः अपि राज्ये नियोजिताः, येन मतदानप्रक्रिया शान्तिपूर्वकं सुचारुतया च सम्पादयितुं शक्यते। प्रधानमन्त्री नरेंद्र मोदी महाराष्ट्र प्रवासे अस्ति। अत्रावधौ प्रधानमन्त्री महाराष्ट्रराज्यस्य वाशिम इत्यत्र पोहरादेवी मन्दिरं गच्छेत्। पोहरादेव्याः मन्दिरं बञ्जारा समुदायीयेभ्यः काशीवत् मन्यते। एतेन सहैव प्रधानमन्त्री वाशिम इत्यत्र बञ्जारा रिक्त नगर संग्रहालयस्य उद्घाटनं कृत्वा पोहरादेवी मन्दिरे सार्वजनिकसमारोहे सम्मिलितः भवेत्। तत्रैव प्रधानमन्त्री बञ्जारा लबाना साधुभिः सह मेलनमपि कुर्यात्। अपराह्नानन्तरं प्रधानमन्त्री ठाणे इत्यत्र विभिन्नानां परियोजनानां शुभारम्भमपि कुर्यात्। ठाणे इत्यत्र प्रधानमन्त्री राज्यप्रशासनस्य मुख्यमन्त्री लाडली बहन इत्यतया योजनया अथ महिला सशक्तीकरणाभियानेन सम्बद्धयोः कार्यक्रमयोः सहभागं कुर्यात्। सहैव असौ सांताक्रूज मेट्रो स्थानतः मेट्रो ट्रेन अथ मेट्रो राइड इति सेवाभ्यः हरितध्वजं प्रदर्शयेत्। प्रधानमन्त्री नरेंद्र मोदी नवदिल्ल्यां गतदिवसे तृतीय कौटिल्यार्थिकसम्मेलनं सम्बोधितवान्। अक्टोबर मासस्य 6 दिनाङ्कं यावत् एतत् सम्मेलनं प्रचलिष्यति। एतस्मिन् सम्मेलने महत्त्वपूर्णार्थिकप्रकरणेषु विचारविमर्शः भवति। सम्मेलने प्रधानमन्त्री भारतीयार्थव्यवस्थायाः उत्कृष्टछविं प्रस्तुतवान्। इस दौरान 15 ट्रिलियन रुपीस यानी 15 लाख करोड़ रुपए से अधिक के डिसीजंस लिए गए हैं। इन्हीं 3 महीनों में भारत में अनेक मेगा इंफ्रास्ट्रक्चर प्रोजेक्ट्स पर काम शुरू हुआ है। हमने देश में 12 इंडस्ट्रियल नोड्स बनाने का भी निर्णय लिया है। हमने देश में 3 करोड़ नए घर बनाने को भी मंजूरी दी है। दिल्ल्यां कौटिल्य आर्थिक सम्मेलनस्य आरम्भं गतदिवसे अभवत्। एतस्मिन् सम्मेलने प्रायः 1,500 भारतीयाः अन्ताराष्ट्रियशिक्षाविद्वांसः, नीतिनिर्मातारः, भारतस्य वैश्विकदक्षिणस्य च अर्थव्यवस्थादिविषये चर्चा अभवत्।
वित्तमन्त्रालयस्य सहयोगेन आर्थिकविकाससंस्थानेन आयोजितस्य एतस्य सम्मेलनस्य उद्घाटनं वित्तमन्त्री निर्मला सीतारमणवर्या कृतवती। वित्तमन्त्रिणा उक्तं यत् एकस्मिन् दशके एव भारतस्य अर्थव्यवस्था दशमस्थानात् पञ्चमस्थानपर्यन्तं तीव्रगत्या वर्धिता अस्ति। तया उक्तं यत् अस्य दशकस्य आयव्ययपत्रं निर्धन महिला युवकृषकान् च निध्याय निर्मास्यन्ते। The largest stakeholders and beneficiaries of the growth process towards Viksit Bharat will be the four major castes, namely the Garib or the poor, Mahilaye or the women, Yuva, the youth, and Annadata, the farmer. Accordingly, the budget in Amritkal will be devised with these stakeholders in mind. उपराष्ट्रपतिः जगदीप धनखडः अद्य प्रतिदिन इति जनसञ्चारमाध्यमसमवायेन आयोजिते कार्यक्रमे सम्मिलितः भवेत्। असौ तत्र ऐषमः आयोज्यमाने कार्यक्रमे मुख्यातिथिरूपेण सहभागं कुर्यात्। छत्तीसगढ़ राज्यस्य बस्तर इत्यत्र नक्सल समुदायं विरुद्ध्य प्रवर्तमाने अभियाने सुरक्षाबलानि महतीं सफलतां प्राप्नुवन्ति। बस्तर संभागे तावत् 30 नक्सलवादिनः मृताः। बृहन्मात्रायां ततः शस्त्राणि अधिगतानि सन्ति। गृहमन्त्री अमित शाह उक्तवान् यत् 26-द्विसहस्रतमाब्दं यावत् नक्सलवादात् मुक्तः भविष्यति देशः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः राजस्थान प्रवासावधौ माउंट आबू इत्यत्र स्वच्छाय स्वस्थाय च समाजाय आध्यात्मिकता इत्येतस्मिन् विषये आयोजिते वैश्विकशिखरसम्मेलने सहभागम् अकरोत्। एतदायोजनं प्रजापिता ब्रह्मकुमारी ईश्वरीय विश्वविद्यालयेन कृतमासीत्। कार्यक्रमसम्बोधनक्रमे राष्ट्रपति पदासीना द्रौपदी मुर्मुः अकथयत् यत् स्वच्छता केवलं बाह्यस्थिते वातावरणे एव न अपितु अस्माकं विचारेषु कर्मसु अपि अपेक्षिता भवति। ये माना जाता है कि स्वच्छ शरीर में ही पवित्र अंतःकरण का वास होता है। सभी परंपराओं में स्वच्छता को महत्व दिया जाता है। कोई भी पवित्र क्रिया करने से पहले स्वयं और अपने परिवेश की साफ सफाई का ध्यान रखा जाता है, लेकिन स्वच्छता केवल बाहरी वातावरण में नहीं बल्कि हमारे विचारों और कर्मों में भी होने चाहिए। तिरुपति मंदिरे प्रसाद रूपेण वितीर्यमानेषु मोदकेषु अशुद्धिमालक्ष्य विवादः प्रवर्तमानः अस्ति। एतस्मिन् प्रकरणे विविधाः याचिकाः शीर्षन्यायालये पञ्जीकृताः आसन्। ताः च आलक्ष्य गतदिने शीर्षन्यायालयेन वादश्रवणम् अनुष्ठितम्। शीर्षन्यायालयेन तावत् सीबीआई इति केन्द्रीयान्वेषणाभिकरणस्य निरीक्षणे स्वतन्त्रस्य 5 सदस्यात्मकस्य एसआईटी इति विशेषान्वेषणदलस्य संघटनाय आदिष्टमस्ति। एतस्मिन् विशेषान्वेषणदले केन्द्रीयान्वेषणाभिकरणस्य अधिकारिद्वयं, राज्यारक्षिविभागस्य आरक्ष्याधिकारिद्वयम् अथ च एफएसएसएआई इत्यस्य एकः सदस्यः भवेत्। शीर्षन्यायालयेन उक्तं यत् प्रसादमोदकेषु अशुद्धेः विषयं ज्ञात्वा विश्वस्मिन् विद्यमानानां भक्तानाम् आस्था क्षतिङ्गता अस्ति। रक्षामंत्री राजनाथ सिंह नवदिल्ल्यां सोसाइटी ऑफ इंडियन डिफेंस मैन्युफैक्चरर्स इत्यस्य 7मं वार्षिकसामान्योपवेशनं सम्बोधितवान्। स्वीय संबोधने सः एसआईडीएम इत्यस्य प्रशंसाम् अकरोत्। भारतस्य रक्षा विनिर्माणस्य भविष्यस्य दिशानिर्णयार्थं एसआईडीएम एकः महत्वपूर्णः मञ्चः अस्ति इति रक्षामन्त्रिणा उक्तम्। तेन उक्तं यत् अस्माकं प्रशासनं सर्वप्रयत्नैः सह प्रयासरतं भविष्यति। विदेशमन्त्री डॉक्टर एस जयशंकरः अक्टोबर मासस्य 15-16 च दिनाङ्के इस्लामाबादे शंघाई सहयोग संघटनस्य शिखरसम्मेलने भागं गृह्णीयात्। सः एतस्मिन् शिखरसम्मेलने भारतस्य प्रतिनिधिमण्डलस्य नेतृत्वं करिष्यति। विदेशमन्त्रालयस्य प्रवक्ता रणधीर जयसवालः एतस्मिन् विषये घोषणां कृतवान्। रेल विभागीय सुरक्षाबलस्य 40तमः स्थापना समारोहः महाराष्ट्रराज्यस्य नासिकनगरे आयोजितं गतः। एतस्मिन् अवसरे रेलमन्त्री अश्विनी वैष्णवः पथसञ्चलनं निरीक्षितवान्। समारोहावसरे रेलमन्त्री विभिन्नश्रेणीषु पदकानि प्रदत्तवान् अथ संज्ञान एषा
इत्येतस्य तन्त्रांशस्य हिन्दीसंस्करणस्य अपि उद्घाटनं कृतवान्। रेलमन्त्री तत्र सविश्वासं कथितवान् यत् शीघ्रमेव जम्मूकश्मीरे नियुक्तेभ्यः रेलविभागीयसुरक्षाबलस्य कर्मिभ्यः बुलेट् प्रूफ् जैकेट् अर्थात् अभेद्यकवचम् अथ शिरस्त्राणमपि प्रदास्यते। आगामिषु 5 वर्षेषु रेलविभागस्य नूतनस्वरूपस्य विषये अपि सः निजविचारान् उपस्थापितवान्। केन्द्रीयमन्त्री पीयूष गोयलः वाशिङ्ग्टन् DC इत्यत्र CSIS इत्यस्मिन् कार्यक्रमे सहभागम् अकरोत्। सम्बोधनक्रमे तत्र असौ उक्तवान् यत् कथम् ऐतिहासिकः परिष्कारः स्थानीयपूर्तिशृङ्खलाः च भारतं वैश्विकविनिर्माणशक्तित्वेन ख्यापयन्ति। एतावदधिगन्तुं वस्तुतः मेक इन इंडिया इत्यस्य पदक्षेपस्य महती भूमिका अस्ति। सहैव केन्द्रीयमन्त्री उक्तवान् यत् सत्सु अपि वैश्विकसम्भावनेषु भारतीय अर्थव्यवस्था तीव्रगत्या प्रवर्धमाना अस्ति। सः उक्तवान् यत् वयं भारतं विश्वस्य शक्तिशाली निर्मितिकेन्द्रं निर्मातुं प्रसिद्धाः स्मः। अनतिचिरमेव हिन्दू स्वयंसेवकसङ्घस्य केनडादेशस्य पूर्वसम्भागस्य आवासीय शिबिरम् आयोजितं गतमासीत्। संस्कृतभारतीसङ्घटनस्य केनडा प्रभागेन अपि एतेन शिबिरेण सह टोरण्टो नगरे कार्यकर्तॄणाम् अभ्यासवर्गः आयोजितः। एतस्मिन् कार्यकर्तृवर्गे 16 कार्यकर्तारः सहभागम् अकुर्वन्। एतस्मिन् कार्यकर्तृवर्गे संस्कृतभारत्याः संयुक्तराज्यामेरिकादेशस्य राष्ट्रीयसञ्चालकस्य श्रीगोविन्दवर्यस्य प्रवासः आयोजितः। असौ तत्रोपस्थितान् सर्वान् कार्यकर्तॄन् बोधितवान्, पाठितवान् च। तत्रैव संस्कृतभारत्याः कार्ययोजनाविषये, व्यवस्थाविषये च चर्चा जाता। अभ्यासवर्गात् पूर्वं कार्यकर्तारः टोरण्टो नगरस्थिते बेप्स् श्री स्वामी नारायणमन्दिरे महामहोपाध्यायं श्री भद्रेशदासस्वामिनं मिलितवन्तः। समारोपसत्रे च अध्यन्तरजालं संस्कृतभारत्याः विश्वविभागसंयोजकः वाचस्पतिः प नन्दकुमारः सर्वान् समबोधयत्। प्रिय वीक्षकाः, सर्वान् संस्कृतानुरागिजनान् वार्तावलीवीक्षकान् च वयं सविनयं विज्ञापयामः यत् वार्तावल्याः नूतनस्य अङ्कस्य प्रसारणम् अद्य सायं 6:30 DD न्यूज़ वाहिन्या भवेत्। एतस्य च पुनः प्रसारणं श्वः रविवासरे प्रातः 7:30 भविष्यति। लभते चार्थसम्पदम्। आयुर्वेद सम्बद्धेषु ग्रन्थेषु ऋतूनां विशिष्टाहारविहारयोः वर्णनमस्ति। शास्त्रं नाम शासनात् शंसनात् शास्त्रमित्याहुः। खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डी शिरः। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।